स्वस्ति श्रीमदखिलभूमण्डलालङ्कारत्रयस्त्रिंशत्कोटिदेवता सेवित श्रीकामाक्षी देवी सनाथ श्रीमदेकाम्रनाथ श्रीमहादेवी सनाथ श्रीहस्तिगिरिनाथ साक्षात्कार परमाधिष्ठान सत्यव्रतनामाङ्कित काञ्ची दिव्यक्षेत्रे शारदामठसुस्थितानाम् अतुलितसुधारसमाधुर्यकमलासन धम्मिल्ल सम्फुल्ल मल्लिका मालिका निष्यन्द मकरन्द झरी सौवस्तिक वाङ्निगुम्फ विजृम्भणानन्द तुन्दिलित मनीषि मण्डलानाम् अनवरताद्वैत विद्या विनोद रसिकानाम् निरन्तरालङ्कृतीकृत शान्तिदान्ति भूम्नाम् सकल भुवन चक्र प्रतिष्ठापक श्रीचक्र प्रतिष्ठा विख्यात यशोऽलङ्कृतानाम् निखिल पाषण्ड षण्ड कण्टकोत्पाटनेन विशदीकृत वेद वेदान्त मार्ग षण्मत प्रतिष्ठापकाचार्याणाम् श्रीमत्परमहंस परिव्राजकाचार्यवर्य श्री जगद्गुरु श्रीमच्छङ्कर भगवत्। स्वस्ति श्रीमदखिल भूमण्डलालङ्कारत्रयस्त्रिंशत्कोटिदेवता सेवित श्रीकामाक्षी देवी सनाथ श्रीमदेकाम्रनाथ श्रीमहादेवी सनाथ श्रीहस्तिगिरिनाथ साक्षात्कार परमाधिष्ठान सत्यव्रतनामाङ्कित काञ्ची दिव्यक्षेत्रे शारदामठसुस्थितानाम् अतुलितसुधारसमाधुर्यकमलासन धम्मिल्ल सम्फुल्ल मल्लिका मालिका निष्यन्द मकरन्द झरी सौवस्तिक वाङ्निगुम्फ विजृम्भणानन्द तुन्दिलित मनीषि मण्डलानाम् अनवरताद्वैत विद्या विनोद रसिकानाम् निरन्तरालङ्कृतीकृत शान्तिदान्ति भूम्नाम् सकल भुवन चक्र प्रतिष्ठापक श्रीचक्र प्रतिष्ठा विख्यात यशोऽलङ्कृतानाम् निखिल पाषण्ड षण्ड कण्टकोत्पाटनेन विशदीकृत वेद वेदान्त मार्ग षण्मत प्रतिष्ठापकाचार्याणाम् श्रीमत्परमहंस परिव्राजकाचार्यवर्य श्री जगद्।